मन्त्रपुष्पम्। योभां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमाभापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। एवं वेद योभामायतनं वेद आयतनवान् भवति। अग्निर्वापामायतनम् आयतनवान् भवति। यो अग्निरायतनं वेद आयतनवान् भवति। आपो वा अग्निरायतनम् आयतनवान् भवति। एवं वेद योपामायतनं वेद आयतनवान् भवति। वायुर्वा अपामायतनम् आयतनवान् भवति। यो वायुरायतनं वेद आयतनवान् भवति। आपो वै वायुरायतनम् आयतनवान् भवति। एवं वेद योपामायतनं वेद आयतनवान् भवति। असो वै तवन्नपामायतनम् आयतनवान् भवति। यो मोक्षतपदायतनं वेद आयतनवान् भवति। आपो वा अमोक्षतपदायतनम् आयतनवान् भवति। एवं वेद योपामायतनं वेद आयतनवान् भवति। चन्द्रमाभापामायतनम् आयतनवान् भवति। यश्चन्द्रमस्यायतनं वेद आयतनवान् भवति। आपो वै चन्द्रमस्यायतनम् आयतनवान् भवति। एवं वेद योपामायतनं वेद आयतनवान् भवति। नक्षत्राणि वा अपामायतनम् आयतनवान् भवति। यो नक्षत्राणामायतनं वेद आयतनवान् भवति। आपो वै नक्षत्राणामायतनम् आयतनवान् भवति। एवं वेद योपामायतनं वेद आयतनवान् भवति। पर्जन्यो वा अपामायतनम् आयतनवान् भवति। यः पर्जन्यस्यायतनं वेद आयतनवान् भवति। आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति। एवं वेद योपामायतनं वेद आयतनवान् भवति। संवत्सरो वा अपामायतनम् आयतनवान् भवति। यत्संवत्सरायतनं वेद आयतनवान् भवति। आपो वै संवत्सरायतनम् आयतनवान् भवति। य एवं वेद योत्सुनाभां प्रतिष्ठितां वेद प्रत्ययेव तिष्ठति। ॐ तत्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः। ॐ राजाधिराजाय प्रसङ्गशाहिने नमो वयं वै श्रवणाय कूर्महे। शमे कामङ्कमहामायमख्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।